श्रीमद्भागवतं पञ्चमस्कन्धः अद सप्तदशोऽध्यायः 12 श्लोकम्। येषु पुरुषाणाम् अयुतपुरुषार्यो वर्षाणां देवकल्पानां नाकायुत प्राणानां वज्रसंकनन बलवयोमोद प्रमुदित महासौरद मिथुन व्यवाय अपवर्ग वर्षधृतैक गर्भ कलत्राणां तत्र तु द्रेतायुकशम कालो वर्धते यत्र देवपदय स्वै स्वैः गणनायकैः विकित मकार्कणाः सर्वर्तु कुसुम स्तबक भल किशलय श्रिय आनम्य मान विडपलद विडपि बीर् उपशुम्भ मान रुचिरगानन आश्रमायाद नवर्ष गिरिद्रोणीषु तथा चामल जलाशयेषु विकचदवि विदनव वनरुकामोद मुदित राजहंस जलकुक्कुट कारण्ड वशारस चक्रवागादिभिः मधुकर निकराकृतिभिः उपकूजितेषु जलक्रीडादिभिः विचित्र विनोदैः सुललित सुरसुन्दरीणां कामकलिलविलास हासलीलावलोका कृष्ट मनोदृष्टयः स्वैरं विकरन्ति। नवस्वभि वर्षेषु भगवान् नारायणो महापुरुषः पुरुषाणां तत् अनुग्रहाय आत्मतत्त्व व्यूहेन आत्मन् आद्याभिः सन्निधीयते। किलावृते तु भगवान् भव एक एव पुमान् हि अन्यस्तत्र भरो निर्विशति भवान्याः शापनिमित्तज्ञो यत्प्रवेक्ष्यतः स्त्रीभावक तत्पश्चात् वक्ष्यामि। भवानीनाथैः स्त्रीगणाद्भुतसहस्रैरवृत्यमानो भगवद चतुर्मूर्तेः महापुरुषस्य दुरीयां तामसी मूर्तिं प्रकृतिमात्मनः सङ्कर्षण संज्ञाम् आत्मसमाधिरूपेण सन्निधाप्यै तत विगृह्णन् पप उपधावति। श्री भगवानुवाच ओं नमो भगवते महापुरुषाय सर्वगुणसंज्ञानाय अनन्ताय अव्यक्ताय नमः इति। भजे भजन्यारणपादपङ्कजं भगश्च कृष्णस्य परम्परायणं भक्तेष्वलं भावितभूतभावनं भवाभगं त्वा भवभावमीश्वरं न यस्य माया गुणचित्तवृद्धिभिः निरीक्षतो हि अन्वभिदृष्टरुज्यते। ईशे यदा नोजितमन्युरं कसां हस्तं न मन्येत जिगीषुरात्मनः असदृशो यप्रतिभाति मायया क्षीबेव मत्वा सवदाम्रलोचनः नैनागवद्भूर्कनयीशिरे क्रिया यत्पादयो स्पर्शनदर्शितेन्द्रियाः यमाकुरस्य सिद्धिजन्म संयमं त्रिभैर्विकीनं यमनन्दमृषयः नवेदसिद्धार्थमिव क्वचित् स्थितं भूमण्डलं मूर्तसहस्रधामशो यस्यात् आसीत् गुणविग्रहो मकान् विज्ञानधिष्ण्यो भगवान् जक्किल यत्सम्भवोगं त्रिवृतो स्वतेजसा वैकारिकं तामसमैन्द्रियं सृजे। ये देवयं यस्य वशे महात्मनः स्थिता शकुन्ता इव शूद्रयन्त्रिताः महानकं वैकृततामसेन्द्रियाः सृजाम सर्वे यदनुग्रहादितं यन्निर्मितां हद्यपि कर्मपर्वणीं मायां जनूयं गुणसर्गमोहितः न वेदनिस्तारणयोगमञ्जसा तस्मै नमस्ते विलयोद आत्मने। इति श्रीमद्भागवतमहापुराणे पञ्चमस्कन्धे सप्तदशोऽध्यायः। श्रीकरये नमः श्रीकरये नमः श्रीकरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।